माता पिता सपुत्रः विश्वे देवा आदित्यः पंचजना आदित्यचामदित्यचरितवम्मा द्योः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरोपदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्मा शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेव यतो यतः समेहसे ततो नो अभयं गुरु जन्नः गुरुप्रजभ्यो भयन्नः वासुदेवः सुतान्तिर्भवतु श्रीमन्नारायणाय नमः लक्ष्मीनारायणाभ्यो नमः उमामहेश्वराभ्यो नमः श्रीपुरन्दराभ्यो नमः माता पितृजनगुरुभ्यो नमः श्रीदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थलदेवताभ्यो